शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। पवित्रमातनुते जगद्युगे पवित्रमात्रनुते तत्र त्राय वा पवित्रमत्रातनुते जगद्युगे पवित्रमत्रातनुते जगद्युगे जगद्युगे पवित्रमात्रतनुते जगद्युगे पवित्रमत्रातनुते जगद्युगे पवित्रमत्रातनुते जगद्युगे पवित्रमत्रातनुते जगद्युगे स्मृतारसक्षालनयेव यत्कथा स्मृता क्षालनयेव यत्कथा स्मृता रसक्षालनयेव यत्कथा कथं न सा मद्गिरमाविलामपि कथं न सा माविलामपि कथं न सा मद्गिरमाविलामपि कथं न सा मद्गिरवामिलामपि स्वसेविनीमेव पवित्रयिष्यति स्वसेविनीमेव पवित्रयिष्यति स्वसेविनीमेव पवित्रयिष्यति पवित्रं अत्रातनुते अत्र आतनुते जगद्युगे स्मृता जगत् युगे जगत् युगे अस्तु द्वयमेव ओके स्मृता रसक्षालनया इव ओके रसक्षालनया इव यत् कथा तत् पद एकपदमेव वा एकमेव खलु यत् कथा कथं न सा मद्गिरं आविलाम् अपि स्वसेविनीम् एव पवित्रयिष्यति तदेव खलु अन्ते पवित्रयिष्यति अत्र पवित्रयिष्यति इति एकः परम् आतनुते आतनुते का किम् आतनुते किमस्ति का किम् आतनुते स्मृता स्मृता कथा यत् कथा
जगद् आतनुते वा? जगत् किम् आतनुते? जगत् पवित्रम् आतनुते। ओके, जगत् पवित्रम् आतनुते। कया इव? रसक्षलनया इव। रसक्षालनया इव। रसक्षालनया इव जगत् पवित्रम् आतनुते। अत्र युगे स्मृता सती। स्मृता। अत्र युगे स्मृता सती। कथम् आगच्छति? अत्र युगे यत्कथा स्मृता सती रसक्षालनया इव जगत् पवित्रम् आतनुते। अत्र युगे यत्कथा स्मृता सती स्मृता सती रसक्षालनया इव जगत् पवित्रम् आतनुते। जगत् पवित्रम् आतनुते। पवित्रयिष्यति। पवित्रयिष्यति। कां पवित्रयिष्यति? आविलाम्। काम्? आविलां स्वसेविनीं पवित्रयिष्यति। काम्? इदं द्वयमपि विशेषणमेव। मद्गिरं। कीदृशं पदम् अस्ति एतत्? प्रथमा विभक्तौ गीर्वाग्वाणी सरस्वती। गीर् शब्दः। गीः गिरौ गिरः। गिरम्। अस्तु। तदर्थमेव अहं किञ्चित् संशयः अभूत् मनसि। कथं न पवित्रयिष्यति इति। कथं न पवित्रयिष्यति? कथं न पवित्र। सा यत्कथा पवित्रम् आतनुते सा आविलामपि स्वसेविनीमेव मद्गिरं कथं न पवित्रयिष्यति? अत्र आविलाम् स्वसेविनीमेव मद्गिरं कथं न पवित्रयिष्यति? सा इति प्रथमम् आगच्छति। कथं न पवित्रयिष्यति? अत्र युगे यत्कथा स्मृता सती रसक्षालनया इव जगत् पवित्रम् आतनुते सा आविलामपि स्वसेविनीमेव मद्गिरं कथं न पवित्रयिष्यति? अत्र युगे यत् कथा स्मृता सती रसक्षालनया इव जगत् पवित्रमातनुते सा कथा आविलामपि स्वसेविनीम् एव मद्गिरं कथं न पवित्रयिष्यति? अत्र किमुच्यते? यत्कथा नाम अत्र युगे नाम कलियुगे। अत्र कलियुगे नाम अत्र युगे नाम कलियुगे यत्कथा यस्य नलस्य कथा स्मृता सती। नाम स्मृता नाम ज्ञायते खलु? स्मरणमात्रेण स्मृता सती सा कथा స్మరించిన అదే గుర్తుపెట్టుకున్నంత మాత్రాన్ని లేకపోతే గుర్తు తెచ్చుకున్నంత మాత్రాన్ని స్మృతా సతి జగత్ ఇదం యద్ జగదస్తి తత్ పవిత్రమాతరుతే తత్ పవిత్రీకరోతి. జగత్ పవిత్రీకరోతి. కిమర్థం?
इति चेत् पूर्वमुक्तं तत् किमर्थमिति किमित्युक्तं पूर्वं किम् इदमुक्तं किमपि कर्कोटकस्य नागस्य दमयन्त्या नलस्य च ऋतुपर्णस्य राजर्षेः कीर्तनं कलिनाशनम् इति तर्हि नलस्य कथायाः स्मरणेन कलिप्रभावस्य नाशः भवति इति तत्र उक्तम् तर्हि सा कथा इदानीम् आविलामपि आविला शब्दस्य कलुषितामपि कलुषितामपि मम गिरं मद्गिरं नाम मम गिरम् इदस्ति इदानीं मया यद् उच्यमाना वाक् यदस्ति नाम नलस्य कथारूपाया वाक् अस्ति सा कथा स्वसेविनीमेव अनन्तरं मया अग्रे किमुच्यते नलस्यैव कथा उच्यते स्वसेविनी नाम आत्मकीर्तनपरा नाम नलकीर्तनपरा इयं वाक् इतः परं मम यद् वाक् अस्ति मद्गिरं कथं न सा पवित्रयिष्यति कुतः न पवित्रीकरोति अवश्यं पवित्रीकरोति यद्यपि मम वाचि दोषाः सन्ति चेदपि सा कथा अत्यन्तम् उत्कृष्टा मया अपि मम वाचा कुत्र व्यापारः क्रियते नलस्य कथा श्रवणेन नाम कथायामेव सः व्यापारः क्रियते इत्यतः कथायाः औत्कृष्ट्यमस्ति इत्यतः मम वाचः यद्यपि दोषाः भवन्ति वाचि मम वाचि यद्यपि दोषाः भवन्ति तथापि इयं या कथा अस्ति तस्याः किम् औत्कृष्ट्यवशात् सः दोषः अपि निर्गतः एव भवति इति इतः परं तेन यद् वक्ष्यमाणमस्ति तस्य इदानीं किं गौरवं सम्पादयति नाम इदानीं कथं भवति यद्यपि मम वाक् दोषयुक्ता स्यात् किन्तु कथायाः औत्कृष्ट्यवशात् सः दोषोऽपि अपगतो भवति रसक्षालनया इव रसशब्देन किमस्ति रसक्षालनं नाम जलेन यथा वा मलिनस्य क्षालनं भवति तद्वत् यस्य कथा जगतः एव मलिनं यदस्ति तदेव तत् क्षालयति चेत् मम वाचि यत् अपवित्रं यत् मालिन्यमस्ति तत्तु अवश्यं क्षालयेत् खलु तर्हि जगति कलिरूपः यः दोषः तस्य क्षालनं जलस्य दोषस्य क्षालनमेव यथा वा भवति तद्वत् अत्रापि भवति इति कृत्वा सा कथा अत्यन्तं किम् उत्कृष्टा इति उच्यते अत्र स्वसेविनी इत्युक्ते नलकीर्तनपरा इत्यर्थः अस्तु आविलाम् इत्युक्ते मालिन्यं दोषः मलिनयुक्तां दोषयुक्तां रसक्षालनया रसस्य क्षालनं रसक्षालनं तया क्षालना इति स्वीकर्तव्यम् क्षालना रसस्य क्षालना रसक्षालना तया रसक्षालनया तदनन्तरं यत् कथा यस्य कथा मद्गिरं मम गिरः मम गीः मद्गीः तां मद्गिरं स्वं सेवते इति स्वसेविनी अत्र वस्तुगत्या अधिकं किमपि नास्ति एकवारं श्लोकं पठतु पवित्रमत्रातनुते जगद्युगे स्मृता रसक्षालनयेव यत् कथा कथं न सा मद्गिरमाविलामपि स्वसेविनीमेव पवित्रयिष्यति